উচ্ছিষ্ট গণপতি সাধনা আমাদের সকলের সিদ্ধি, বশীকরণ, শত্রু দমন এবং ব্যবসা ও চাকরির ক্ষেত্রে আমূল পরিবর্তন নিয়ে আসতে পারে। এই উচ্ছিষ্ট গণপতি সাধনার একটা অংশ হচ্ছে উচ্ছিষ্ট গণপতি স্তোত্র। কোনো কারণবশত আমরা যদি উচ্ছিষ্ট গণপতির প্রয়োগ করতে না পারি, তখন এই স্তোত্র রোজ যদি 108 বার শ্রবণ করা যায়, তাহলে সমপরিমাণ ফল প্রদান হয়। টানা 1 মাস যদি এই স্তোত্র রোজ নিজ কানে শোনা যায়, তাহলে আমূল পরিবর্তন আসে জীবনের মধ্যে। এই স্তোত্রটি প্রতিদিন শুনুন, আপনার জীবন অবশ্যই বদলে যাবে। श्री उच्छिष्ट गणपति स्तोत्रम्। देव्योवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि त्रिणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितिजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भैरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडाश्यपीतौ स्वार्थं मुदेसौ कलभाननोस्तु सिञ्चामनागं शिशुभावमाप्तं येनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदभिह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन त्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस् तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति
वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मदतस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्ट गणेश स्तोत्रम् श्रीगणपतिर्पणमस्तु। ॐ गङ्गणपतये नमः। श्री उच्छिष्ट गणपति स्तोत्रम्। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि त्रिणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च तं सेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भूभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितिजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भैरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडाश्यपीतौ स्वार्थं मुदेसौ कलभाननोस्तु सिञ्चामनागं शिशुभावमाप्तं येनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदभिह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन त्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं
दारिद्र्यसङ्घं सविदारयेन्नः श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्टगणेशस्तोत्रम् श्रीगणपतेर्पणमस्तु। ॐ गङ्गणपतये नमः। श्री उच्छिष्टगणपतिस्तोत्रम्। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि त्रिणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्यैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैर्पसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितिजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भैरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडाश्यपीतौ स्वार्थं मुदेसौ कलभाननोस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदभिह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन त्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस् तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मदतस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्टगणेशस्तोत्रम् श्रीगणपतेर्पणमस्तु। ॐ गङ्गणपतये नमः। श्री उच्छिष्टगणपतिस्तोत्रम्। देव्युवाच नमामि देवं सकलार्थदं तं
सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि त्रिणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च तं सेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भूभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहीद्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितिजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भैरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडाश्यपीतौ स्वार्थं मुदेसौ कलभाननोस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदभिह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन त्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्टगणेशस्तोत्रम् श्रीगणपतेर्पणमस्तु। ॐ गङ्गणपतये नमः। श्री उच्छिष्टगणपतिस्तोत्रम्। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि त्रिणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं
षडक्षरात्मानमनल्पभूषम् मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितम् देवमनाथकल्पम् रूपम् मनोज्ञम् शरणम् प्रपद्ये वेदान्तवेद्यम् जगतामधीशम् देवादिवन्द्यम् सुकृतैकगम्यम् स्तम्भैरमास्यम् ननु चन्द्रचूडम् विनायकम् तम् शरणम् प्रपद्ये भवाख्यदावानलदह्यमानम् भक्तम् स्वकीयम् परिषिञ्चते यः गण्डश्रुताम्भूभिरनन्यतुल्यम् वन्दे गणेशम् च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रम् सुषुण्डया मुग्धतया स्वकीयम् भग्नम् विषाणम् परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारम् जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यम् दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मम् ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यम् मुमोच भूत्वा चतुरो गणेशः निरन्तरम् संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तम् स्मरेद्गजास्यम् निजहृत्सरोजे विश्वेशमौलिस्थितिजह्नुकन्या जलम् गृहीत्वा निजपुष्करेण हरम् सलीलम् पितरम् स्वकीयम् प्रपूजयन् हस्तिमुखः सपायात् स्तम्भैरमास्यम् घुसृणाङ्गरागम् सिन्दूरपूरारुणकान्तकुम्भम् कुचन्दनाश्लिष्टकरम् गणेशम् ध्याये स्वचित्ते सकलेष्टदम् तम् सभीष्ममातुर्निजपुष्करेण जलम् समादाय कुचौ स्वमातुः प्रक्षालयामास षडाश्यपीतौ स्वार्थम् मुदेसौ कलभाननोऽस्तु सिञ्चामनागम् शिशुभावमाप्तम् केनापि सत्कारणतो धरित्र्याम् वक्तारमाद्यम् नियमादिकानाम् लोकैकवन्द्यम् प्रणमामि विघ्नम् आलिङ्गितम् चारुरुचा मृगाक्षा सम्भोगलोलम् मदभिह्वलाङ्गम् विघ्नौघविध्वंसनसक्तमेकम् नमामि कान्तम् द्विरदाननम् तम् हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन त्वदन्तकोट्या निखिलम् लिखित्वा दन्तम् पुराणम् शुभमिन्दुमौलिस् तपोभिरुग्रम् मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातम् विश्वेश्वरम् वाग्भिरभिष्टुवन्ति वाचाम् निमित्तम् सनिमित्तमाद्यम् पदम् त्रिलोक्या मदतस्तुतीनाम् सर्वैश्च वन्द्यम् न च तस्य वन्द्यः स्थाणोः परम् रूपमसौ सपायात् इमाम् स्तुतिम् यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तम् दारिद्र्यसङ्घम् सविदारयेन्नः श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्ट गणेशस्तोत्रम् श्रीगणपतेर्पणमस्तु। ॐ गङ्गणपतये नमः।